कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। तामसादपि भूतादेर्विकुर्वाणादमुन्नवः तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टुदृश्ययोः नवसोदविकुर्वाणादभूत्पर्शगुणोऽनिलः परान्वयाच्च शब्दवांश्च प्राणवोजस्सहो बलम् वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उदपद्यत तेजो वै रूपवत्स्पर्शशब्दवत् तेजसस्तु विकुर्वाणाद् आसीदम्बोरसात्मकं रूपवत्स्पर्शवच्चाम्बो घोषवच्च तदन्वयात् वैकाविशेषस्तु विकुर्वाणादम्बसो गन्धवानभूत् परान्वयाद् रसस्पर्शरूपशब्दगुणान्वितः वैकारिकान्मनो जज्ञे देवा वैकारिका दश दिग्वातार्कप्रथितोष्वि वह्नीन्द्रोपेन्द्रमित्रकाः तैजसत्तु विकुर्वाणात् इन्द्रियाणि दशाभवन् ज्ञानशक्तिक्रियाशक्तिर्बुद्धिप्राणश्च तैजसौ श्रोत्रत्वज्ञानधृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः ये असङ्गता भावाः भूतेन्द्रियमनोगुणाः यदा यतननिर्माणेन शेकुः ब्रह्मवित्तमा तदा संहृत्य चान्योन्यं भगवच्छक्तिचोदिताः सत्त्वम् उपादाय नो भयं ससृजिर्हृदः ससृजिर्हि अधः वर्षपूगसहस्रान्ते तदण्डम् उदकेशयं कालकर्मस्वभावस्तो जीवो अजीवम् अजीजनते अजीवो अजीवम् अजीजनते स एष पुरुषस्तस्मादण्डं निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिबाह्वक्षिः सहस्राननशीर्षवान् यस्य इहा अवयवैः लोकान् कल्पयन्ति मनीषिणः ऊर्वादिभिः अधः सप्त ऊर्ध्वं जगनादिभिः एतद्वक्तव्यम् एवं किल एवं पञ्चत्रिंशः अभूत् स एव तदेव यस्य इह अवयवैः लोकान् कल्पयन्ति मनीषिणः आमामाम् षट्त्रिंशः उर्वादिभिः ऊर्वादिभिः अधः सप्त ऊर्ध्वं जगनादिभिः नाभ्या आसीत् अन्तरिक्षं शीर्ष्णोद्यौ समावर्तत इति पुरुषसूक्ते भगवतः श्रीमन्नारायणस्य अङ्गेभ्यः लोकानां सृष्टिः तत्र उक्ता वर्तते। नाभ्यासासीत् अन्तरिक्षम् इत्यादि। एवञ्च भगवतः अङ्गैरेव चतुर्दशलोकाः समुत्पन्नाः। भगवानेव सृष्टिकर्ता भवति। मदीयाश्च अवयवाः लोकरूपत्वेन परिणमिताः इति ज्ञानिनः जानन्ति इति इदानीं ब्रह्मा वदति। ब्रह्मा एवं वदति इत्यर्थः। यस्येह अवयवैः लोकान् कल्पयन्ति मनीषिणः सः परमात्मा वर्तते। परमात्मनः अपि च मदीय अवयवैः चतुर्दशलोकानां सृष्टिः अभूत् इति ज्ञानिनः कल्पयन्ति जानन्ति। तत्कथम् इति चेत् ऊर्वादिभिः अधः ऊरु वर्तते तदारभ्य अधः पाद अधपर्यन्तं सप्त पाताललोकाः एवं कटिप्रदेशमारभ्य शिरः पर्यन्तं भूः भुवः स्वहः महः जनः तपः सत्यम् इति सप्तलोकाः समुत्पन्नाः इति वदन्ति। अत्र एवं ज्ञातव्यं भवति एते लोकाः इदानीं कस्मात् समुत्पन्नाः? किं विष्णोः अङ्गेभ्यः
एते लोकाः समुत्पन्नाः उत ब्रह्मणः अंगेभ्यः इति चेत् परमात्मनः अवयवैः एवं ब्रह्मणश्च अवयवैः लोकानाम् उत्पत्तिः अत्र उच्यते। परन्तु परमात्मनः अवयवाः लोकसृष्टिं प्रति स्वतन्त्ररूपेण कर्तृतां भजन्ति अवयवाः। ब्रह्मणः अवयवाः लोकान् प्रति उपादानकारणम् इत्युच्यन्ते, अर्थात् परिणामिकारणत्वं। तस्मादेव अवयवैः इत्यत्र तृतीया विभक्तिः वर्तते। कर्तृर्थे तृतीया विभक्तिः विष्णुपक्षे, ब्रह्मपक्षे पुनः मुख्यार्थः। ब्रह्मपक्षे मुख्यरूपेण कर्तृत्वम् अवयवानां न भवति। अतः तत्र अमुख्यार्थत्वम्। हरेः अवयवैः लोकाः सृष्टाः इति विकल्पनं साक्षात् सत्यम्, अतो अन्यस्मात् व्यावहारिकम् उच्यते इति उच्यते। अत्र हरेः अवयवैः लोकाः सृष्टाः इति यत् उक्तं तत्पुनः सत्यं, तत् सत्यम् इति ज्ञातव्यम्, अबाधितं भवति। ब्रह्मणः अवयवैः लोकाः सृष्टाः इति यदुक्तं तत् व्यवहारमात्रम् इति मत्स्यपुराणे उक्तम्। अतः अवयवजन्य लोकान् अवयवाः अतः लोकानाम् अवयवजन्यत्वम् अङ्गीकृतम्। एवञ्च अवयवाः एव लोकाः इति उपासना क्रियते, तत् समीचीनम्। तत्तदवयप्रभवानां तत्तदवयवत्वेन उपासनं युक्तम् इति वीरराघवव्याख्याने यदुक्तं तत् मत्स्यपुराणस्य विरुद्धम्। तत्तदवयप्रभवानां तत्तदवयवत्वेन उपासनं तत्तदवयवत्वेनैव लोकानाम् उपासनं करणीयम् इति वीरराघवे उच्यते। तत् अयुक्तं। यतः उभयता लोकानाम् उत्पत्तिर्भवति। हरेः अवयवैः लोकाः सृष्टाः। एवञ्च अत्र हरेः अवयवानां कीदृशं कारणत्वं लोकान् प्रति इति चेत् तत्र निमित्तकारणत्वं, परिणामिकारणत्वं न, निमित्तकारणत्वम्। एवञ्च ब्रह्मणः अवयवैः लोकाः सृष्टाः इति यदुच्यते तत्र परिणामिकारणत्वम्, अर्थात् उपादानकारणत्वम्। ब्रह्मणः ये अवयवाः सन्ति ते अवयवाः एव लोकत्वेन परिणताः इति कथनं वरम्। अतः ब्रह्मणः अवयवैः लोकाः समुत्पन्नाः, एवं भगवता विष्णोः अवयवेभ्यः लोकाः समुत्पन्नाः इत्यपि उच्यते। उभयमपि समीचीनं सम्यक् वर्तते इति उच्यते। तदेव उक्तं हरेरवयवैर्लोकाः सृष्टा इति विकल्पनं साक्षात् सत्यम्, अतो अन्यस्मात् व्यावहारिकम् उच्यते। अर्थात् ब्रह्मणः अवयवेभ्यः लोकाः सृष्टाः इति औपचारिकप्रयोगः केवलं साक्षात् स्वातन्त्र्यं स्वीकृत्य स्वतन्त्रतया ब्रह्मणः अवयवानां लोकसज्जनकर्तृत्वं नाङ्गीक्रियते। ब्रह्मणः
ये अवयवाः सन्ति ते एव अवयवाः लोकत्वेन चतुर्दशलोकत्वेन परिणताः इति वक्तव्यम्। यस्येह अवयवैर्लोकान् कल्पयन्ति मनीषिणः पूर्वादिभिः अधः सप्त सप्तोर्ध्वं जगनादिभिः। हरेरवयवैर्लोका सृष्टा इति विकल्पनं साक्षात् सत्यम्। अतो अन्यस्मात् यत् स्रष्टृत्वम् उच्यते तत् व्यावहारिकम् उच्यते इति मत्स्यपुराणे उक्तम्। ब्राह्मणोऽस्य मुखमासीत् इति पुरुषसूक्ते वर्तते। एवञ्च भगवतः यद्विराट् रूपं वर्तते तस्माद् विराट् रूपादेव ब्राह्मणादिवर्णानाम् उत्पत्तिं कथयन्ति। उत्पत्तिं वदति भगवती श्रुतिः। पुरुषसूक्तम् एवं वदति तत् कथम् इति चेत् तदुच्यते। ब्राह्मणजातिः कथं वा हरेः सकाशात् समुत्पन्ना इति। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्भ्यां शूद्रो आजायत इति उच्यते अस्माभिः। तत्र जातीनाम् उत्पत्तिः कथं भवति भोः? जातिः किं काचित् मूर्तिर्वा? नैव, जातिः मूर्तिः न। मूर्तपदार्थानाम् एव उत्पत्तिः भवति। जातिः इति अमूर्तपदार्थः, तस्य मुखेन उत्पत्तिः इति कथं वक्तुं शक्यते इति प्रश्नस्य ब्रह्मा एव नारदं प्रति उत्तरं वदति। पुरुषस्य मुखं ब्रह्मा क्षत्रम् एतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रो व्यजायत इति उक्तं। भागवते एव उक्तम्। अर्थात् विराट पुरुषस्य मुखं यद्वर्तते तस्मात् ब्राह्मणः, बाहुभ्यां क्षत्रियाः, ऊर्वोस्सकाशात् वैश्यः, पादाभ्यां पुनः शूद्राः समुत्पन्नाः इति उच्यते। तत्र आपाततः अयमेव अर्थः। अत्र पुरुषसूक्ते भागवते च ब्राह्मणानां मुखादुत्पत्तिः इति कथनेन मुखाभेदः उच्यते। ब्राह्मणानां क्षत्रियस्य बाहुसमुत्पन्नत्वे तत्रापि क्षत्रियस्य विष्णोः बाहोश्च अभेदः कथितः स्यात्। कार्यकारण एतत् कुतः एवमुच्यते इति चेत् कार्यकारणमयोर्मध्ये भेदाभेदः वर्तते इति शुकदेवव्याख्याने एवमुक्तम्। परन्तु भेदाभेदः मुखस्य ब्राह्मणानाञ्च भेदाभेदः इति नास्माभिरङ्गीक्रियते। परन्तु अत्र कथं व्याख्यानं करणीयम् इति चेत् वस्तुतः हरेः यन्मुखं वर्तते तन्मुखस्य ब्राह्मणजातिं प्रति निमित्तकारणत्वम् अङ्गीक्रियते। यत्र निमित्तकारणत्वम् अङ्गीक्रियते तर्हि तत्र भेदः एव भवति, न अभेदः। यदि भेदाभेदः अङ्गीक्रियते चेत् तदन्यत्। परन्तु यद्यपि निमित्तं कारणं भवति भगवतः हरेः मुखम्, एवञ्च अत्यन्तं भेदः एव वर्तते। मुखबाहुभ्यां समुत्पन्नानां मुखं बाहुः इत्येव कथनं पुनः एतस्मिन् विषयेपि ब्रह्मपुराणवचनं वर्तते। तत्र सप्तसु प्रथमा इति वर्तते। एवञ्च सप्तविभक्त्यर्थेषु
प्रथमाविभक्तिप्रयोगः क्रियते शास्त्रे सप्तविभक्त्यर्थेऽपि प्रथमाविभक्तिप्रयोगः दृश्यते शास्त्रे अतः अत्रापि तत्सूत्रम् अनुसृत्य एतद् व्याकरणसूत्रं सप्तसु प्रथमा इति व्याकरणसूत्रं वर्तते एवञ्च एतद् व्याकरणसूत्रम् अनुसृत्य मुखं बाहवः इति प्रथमाविभक्तिः पञ्चम्यर्थे उक्तम् इति ज्ञातव्यम् अर्थात् बाहुभ्यां तत्र मुखं बाहवा इति प्रथमाविभक्तिः पञ्चम्यर्थे अर्थात् मुखात् ब्राह्मणजातिः समुत्पन्ना बाहुभ्यां क्षत्रियजातिः समुत्पन्ना इति पञ्चम्यर्थे तत्र प्रथमाविभक्तिप्रयोगः क्रियते तदेव उक्तम् अत्र पुरुषस्य मुखं ब्रह्म क्षत्रमेधस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रो व्यजायत इति भागवतश्लोके स्पष्टं वर्तते अत्र कथं पुरुषस्य मुखं ब्रह्म भवति वा मुखात् इति वक्तव्यं मुखं ब्रह्म इति कथम् उक्तम् इति चेत् सप्तसु प्रतिमा इति सूत्रम् अनुसृत्य सप्तविभक्त्यर्थेऽपि प्रथमाविभक्तिप्रयोगः क्रियते अतः मुखं ब्रह्म इत्यस्य मुखम् इत्यस्य मुखात् इत्यर्थः मुखात् ब्रह्म ब्राह्मणजातिः समुत्पन्ना एवमेव क्षत्रमेतस्य बाहवः इति वर्तते बाहवः इत्यस्य अर्थः कः बाहुभ्याम् अथवा बाहुभ्यः क्षत्रियजातिः समुत्पन्ना इति वक्तव्यम् अतः पुरुषसूक्ते पुनः ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः इति वर्तते ब्राह्मणोऽस्य मुखम् आसीत् इति वर्तते अयं ब्राह्मणः भगवतः विष्णोः मुखम् इत्येव उच्यते किं मुखस्य ब्राह्मणस्य च किम् अभेदो वा नैव अभेदः पञ्चम्यर्थे प्रथमाविभक्तिः तत्र प्रयुक्ता इति ज्ञातव्यम् यथा जीवः ब्रह्म इति यत्र यत्र उच्यते तत्रापि अयं जीवः ब्रह्मणा समुत्पन्नः इत्येव अर्थः स्वीकरणीयः जीवः ब्रह्म इति चेत् जीवब्रह्मणोः किम् अभेदः अत्र उच्यते वा नैव जीवः ब्रह्म इति यदि कथ्यते तत्र सर्वत्रापि अयं जीवः ब्रह्मणा समुत्पन्नः इत्यर्थः स्वीकरणीयः तदुक्तं ब्रह्मपुराणे किमुक्तं ब्राह्मणो मुखमित्येव मुखात् जातत्वहेतुतः मुखात् यस्मात् कारणात् ब्राह्मणः सञ्जातः तस्मात् किं मुखम् इत्येव उच्यते यथावत् श्रुतौ तद्वत् जीवो ब्रह्मेति वाग्भवेत् जीवो ब्रह्म इत्युच्यते अर्थात् जीवः ब्रह्मणः सकाशात् समुत्पन्नः इत्यर्थः तत्रापि यथा स्वीक्रियते तद्वदेव अत्रापि स्वीकरणीयम् इति उच्यते पञ्चमाध्यायः समाप्तः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रो विधायत ब्राह्मणो मुखमित्येव मुखाज्जातत्वहेतुतः यथा अवदत् श्रुतौ तद्वत् जीवो ब्रह्मेति वाग्भवेत् इति ब्राह्मे एतत् पञ्चम्यर्थे प्रथमा इति ज्ञातव्यम् इति पञ्चमः अध्यायः समाप्तः इदानीं षष्ठोऽध्यायः एवञ्च आचार्य समाप्तः अस्मात् ग्रन्थे इतोपि श्लोकाः केचन सन्ति वर्तन्ते वा आहा ब्रूमः
अत्रापि वर्तन्ते। भूर्लोककल्पितः पद्भ्यां भुवर्लोकस्य नाभितः हृदा स्वर्लोकपुरसा महर्लोको महात्मनः। एतद् उच्यते। पूर्वादिभिः इति उक्तं, तत्र सामान्यतः उक्तं चतुर्दश लोकसृष्टिम् इदानीं प्रपञ्चयति। विस्तृतेन रूपेण चतुर्दश लोकानां भगवतः कस्मादङ्गात् सृष्टिः अभूत् इत्येतदुच्यते। भूर्लोकः कल्पितः पद्भ्याम् इति वर्तते। भूर्लोकः, भूः इति अत्र अव्ययं। भूः भुवौ भुवः इति नार्थः। भूः इति अत्र अव्ययं। भूमेः भूः इति नामान्तरं वर्तते। अतः भूः लोकः इत्यर्थः इत्यस्य भूः इति नामकः लोकः इत्यर्थः। भूर्लोकः पद्भ्यां जातः इति कल्पितः, ज्ञातः इत्यर्थः। कल्पितः इत्यस्य ज्ञातः इत्यर्थः। पद्भ्यां भूर्लोकः कल्पितः इत्यर्थः। एवमग्रेपि भूः भुवः इति वर्तते। भुवः लोकः अस्य नाभितः। नाभिप्रदेशात् भुवः, भुवः इत्यस्य कः लोकः? अन्तरिक्षलोकस्य भुवः इत्यर्थः। आद्रिंद अस्माकं प्राणायामप्रसङ्गे एतदुच्यते। एवं गृहीत्वा ओं भूः, ओं भुवः, ओं स्वहः, ओं महः, ओं जनः, ओं तपः, ओं सत्यम् इति सप्तलोकानाम् उद्घोषणं क्रियते। भूः इत्यस्य भूर्लोकः, भुवः इत्यस्य अन्तरिक्षलोकः। भूर्लोकात् उपरि वर्तते किल अवकाशः, अयमेव अन्तरिक्षलोकः भवति। इदमपि अव्ययं, भुवः इति अव्ययम्। अनन्तरं जगनपादयोः सामीप्यात्, जगनदेशः पाददेशः, तयोः सामीप्यात् जगनादिभिः इत्यनेन अत्र विरोधः नास्ति। तदुच्यते हृदा स्वर्लोकः इति वर्तते। हृदयप्रदेशेन स्वर्लोकः, उरसा महर्लोकः, महात्मनः उरसा महर्लोकः समुत्पन्नः इति अत्र उच्यते। अर्थात् इदानीं पातालादारभ्य भूमिपर्यन्तं ये लोकाः सन्ति, ते लोकाः पादमारभ्य कटिपर्यन्तं, पातालादारभ्य भूमिपर्यन्तं लोकाः समुत्पन्नाः। नाभिः वर्तते, नाभिप्रदेशम् आरभ्य अन्तरिक्षलोकः, अनन्तरं हृदयं, हृदयात् स्वर्गलोकः, वक्षस्थलमन्यते, वक्षस्थलात् महर्लोकः, कण्ठात् जनलोकः, चक्षुर्भ्यां तपोलोकः, शिरसः सत्यलोकः। एवं लोकाः समुत्पन्नाः इत्युच्यते। भूर्लोककल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः इति अत्र वर्तते। नाभितः अन्तरिक्षलोकः, नाभिमध्ये भूलोकः कल्पितः। एवं क्रमेण अत्र अर्थः अस्माभिः ज्ञातव्यः भवति। अनन्तरम् एवञ्च सप्तलोकानाम् उल्लेखः अत्र कृतः। पुनः सप्तलोकाः वर्तन्ते। अतल वितल सुतल तलातल रसातल महातल पाताल इति पुनः सप्तलोकाः सन्ति। तत्र कटिभ्याम् अतलं कृप्तम्, ऊरुभ्यां वितलं विभोः, जानुभ्यां सुतलं कृप्तं, जङ्घाभ्यां तु तलातलं, महातलं तु गुल्फाभ्यां, प्रपदभ्यां रसातलं, पातालं पादतलतः इति लोकमयः पुमान् इति उक्तम्। अतः अत्र उच्यते
कटिप्रदेशात् अतललोकम् अतललोकः ऊर्वो ऊरुप्रदेशात् वितललोकः एवं वितललोकः जानुप्रदेशात् सुतललोकः अनन्तरं झङ्गप्रदेशात् तलातललोकः गुल्फा प्रदेशात् महातलः अनन्तरं प्रपदाभ्यां पुनः रसातलः अनन्तरं पादतलभागतः पाताललोकः इति अयं लोकमयः पुमान् इति उच्यते। भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकस्तु नाभितः स्वर्लोकः कल्पितो मूर्ध्नि इति वा लोककल्पना इति पुनः अन्यथा पुनः अत्र उच्यते पुनः। अथवा एवमपि वक्तुं शक्यते पादाभ्यां भूर्लोकः नाभिप्रदेशात् भूर्लोकः शिरसः स्वर्लोकः स्वर्लोकः एवं लोकत्रयं विराट् पुरुषः निर्मितवान् इत्यपि उपासनां ज्ञानिनः कुर्वन्ति इत्यपि अर्थं वक्तुम् अत्र शक्यते। एवञ्च अन्यः विशेषः अत्र नास्ति, अयमेव अत्र विशेषः। ग्रीवायां जनलोकश्च तपोलोकस्य नेत्र्योः मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यामतलं क्लृप्तम् ऊरुभ्यां वितलं विभोः जानुभ्यां सुतलं क्लृप्तं जङ्घाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलतः इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भूर्लोकस्तु नाभितः स्वर्लोकः कल्पितो मूर्ध्नि इति वा लोककल्पना इति द्वितीयस्कन्धे पञ्चमोऽध्यायः समाप्तः। हरये नमः। हरये नमः। हरये धन्यवादः। नमः।